परमार्थस्तुति। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। श्रीमद्गृध्रसरस्तीर पारिजातमुपास्महे यत्र तुङ्गैरतुङ्गैश्च प्रणतैर्गृह्यते फलम्। श्रीमद्गृध्रसरस्तीर पारिजातमुपास्महे यत्र तुङ्गैरतुङ्गैश्च प्रणतैर्गृह्यते फलम्। गुरुभिस्त्वदनन्य सर्वभावैः गुणसिन्धौ कृतसंप्लवस्त्वदीये रणपुङ्गव वन्दिभावमिच्छन् अहमस्म्येकम् अनुग्रहास्पदं ते गुरुभिस्त्वदनन्य सर्वभावैः गुणसिन्धौ कृतसंप्लवस्त्वदीये रणपुङ्गव वन्दिभावमिच्छन् अहमस्म्येकमनुग्रहास्पदं ते। भुवनाश्रय भूषणास्त्रवर्गम् मनसि त्वन्मयताम् ममातनोतु वपुराहवपुङ्गव त्वदीयं महिषीणाम् अनिमेषदर्शनीयम् भुवनाश्रय भूषणास्त्रवर्गं मनसि त्वन्मयतां ममातनोतु वपुराहवपुङ्गवत्वदीयं महिषीणामनिमेषदर्शनीयम्। अभिरक्षितुम् अग्रतस्थितं त्वाम्
प्रणवे पार्थरथे च प्रणवे पार्थरथे च भावयन्तः भावयन्तः अहितप्रशमैः अहितप्रशमैः अयत्नलभ्यैः अयत्नलभ्यैः कथयन्त्याहव कथयन्त्याहव पुङ्गवं गुणज्ञाः पुङ्गवं गुणज्ञाः अभिरक्षितुमग्रतस्थितं त्वां प्रणवे पार्थरथे च भावयन्तः अहितप्रशमैरयत्नलभ्यैः कथयन्त्याहव पुङ्गवं गुणज्ञाः कमलानिरपाय कमलानिरपाय धर्मपत्नी धर्मपत्नी करुणाद्याः करुणाद्याः स्वयमृत्विजो गुणास्ते स्वयमृत्विजो गुणास्ते अवनं श्रयताम् अवनं श्रयताम् महीनमाद्यं महीनमाद्यं स च धर्मः स च धर्मः त्वदनन्यसेवनीयः त्वदनन्यसेवनीयः कमलानिरपाय धर्मपत्नी करुणाद्या स्वयमृत्विजो गुणास्ते अवनं श्रयतामहीनमाद्यं स च धर्मस्त्वदनन्यसेवनीयः कृपणाः सुधियः कृपणाः सुधियः कृपासहायं कृपासहायं शरणं त्वां रणपुङ्गवप्रपन्नाः रणपुङ्गवप्रपन्नाः अपवर्गनयात् अपवर्गनयात् अनन्यभावाः अनन्यभावाः वरिवस्या वरिवस्या रसमेकमाद्रियन्ते रसमेकमाद्रियन्ते कृपणाः सुधियः कृपासहायं शरणं त्वां रणपुङ्गवप्रपन्नाः अपवर्गनयादनन्यभावाः वरिवस्या रसमेकमाद्रियन्ते अवधीर्य अवधीर्य चतुर्विधं पुमर्थम् चतुर्विधं पुमर्थम् भवदर्थे विनियुक्तजीवितः सन्
विनियुक्तजीवितः सन् लभते भवतः फलानि जन्तुः निखिलान्यत्र निदर्शनं जटायुः अवधीर्य चतुर्विधं पुमर्थं भवदर्थे विनियुक्तजीवितः सन् लभते भवतः फलानि जन्तुः निखिलान्यत्र निदर्शनं जटायुः शरणागत रक्षणव्रती मां न विहातुं रणपुङ्गवार्हसि त्वं विदितं भुवने विभीषणो वा यदि वा रावण इत्युदीरितं ते शरणागतरक्षणव्रती मां न विहातुं रणपुङ्गवार्हसि त्वं विदितं भुवने विभीषणो वा यदि वा रावण इत्युदीरितं ते भुजगेन्द्र गरुत्मदादिलभ्यैः त्वदनुज्ञानुभव प्रवाहभेदैः स्वपदे रणपुङ्गव स्वयं मां परिचर्याविभवैः परिष्क्रियेथाः भुजगेन्द्रगरुत्मदादिलभ्यैः त्वदनुज्ञानुभवप्रवाहभेदैः स्वपदे रणपुङ्गव स्वयं मां परिचर्याविभवैः परिष्क्रियेथाः विमलाशय वेङ्कटेशजन्मा रमणीया रणपुङ्गवप्रसादात् अनसूयुभिः आदरेण भाव्या परमार्थस्तुतिः
अन्वहं प्रपन्नैः विमलाशय वेङ्कटेश जन्मा रमणीयार्णपुङ्गवप्रसादात् अनसूयुभिरादरेण भाव्या परमार्थस्तुतिरन्वहं प्रपन्नैः। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। श्रीमद्गृध्रसरस्तीर पारिजातमुपास्महे यत्र तुङ्गैरतुङ्गैश्च प्रणतैर्गृह्यते फलम्। श्रीमद्गृध्रसरस्तीर पारिजातमुपास्महे यत्र तुङ्गैरतुङ्गैश्च प्रणतैर्गृह्यते फलम्। गुरुभिस्त्वदनन्यसर्वभावैः गुणसिन्धौ कृतसम्प्लवस्त्वदीये रणपुङ्गववन्दिभावमिच्छन् अहमस्म्येकमनुग्रहास्पदं ते। भुवनाश्रयभूषणास्त्रवर्गं मनसि त्वन्मयतां ममातनोतु वपुराहवपुङ्गवत्वदीयं महिषीणामनिमेषदर्शनीयम्। अभिरक्षितुमग्रतस्थितं त्वां प्रणवे पार्थरथे च भावयन्तः अहितप्रशमैरयत्नलभ्यैः कथयन्त्याह वपुङ्गवं गुणज्ञाः। कमला निरपाय धर्मपत्नी करुणाद्या स्वयमृत्विजो गुणास्ते अवनं श्रयतामहीनमाद्यं स च धर्मस्त्वदनन्यसेवनीयः। कृपणाः सुधियः कृपासहायं शरणं त्वां रणपुङ्गवप्रपन्नाः अपवर्गनयादनन्यभावाः वरिवस्यारसमेकमाद्रियन्ते। अवधीर्य चतुर्विधं पुमर्थं भवदर्थे विनियुक्तजीवितः सन् लभते भवतः फलानि जन्तुः निखिलान्यत्र निदर्शनं जटायुः। शरणागतरक्षणव्रतीमां न विहातुं रणपुङ्गवार्हसि त्वं विदितं भुवने विभीषणो वा यदि वा रावण इत्युदीरितं ते। भुजगेन्द्रगरुत्मदादिलभ्यैः त्वदनुज्ञानुभवप्रवाहभेदैः स्वपदेर्णपुङ्गवः स्वयं मां परिचर्याविभवैः परिष्क्रियेथाः। विमलाशय वेङ्कटेश जन्मा रमणीयार्णपुङ्गवप्रसादात् अनसूयुभिरादरेण भाव्या परमार्थस्तुतिरन्वहं प्रपन्नैः। विमलाशय वेङ्कटेश जन्मा रमणीयार्णपुङ्गवप्रसादात् अनसूयुभिरादरेण भाव्या परमार्थस्तुतिरन्वहं प्रपन्नैः। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।